श्रीगणेशाय नमः। स्कन्द उवाच योगीश्वरो महासेनः कार्तिकेयोगिनन्दनः स्कन्दः कुमारस्सेनानी स्वामी शङ्करसम्भवः गाङ्गेयस्ताम्रचूडश्च ब्रह्मचारी शिखिध्वजः तारकारिरुमापुत्रः क्रौञ्चारिश्च षडाननः शब्दब्रह्मसमुद्रश्च सिद्धः सारस्वतो गुहः सनत्कुमारो भगवान् भोगमोक्षफलप्रदः शरजन्मागणाधीश पूर्वजो मुक्तिमार्गकृतो सर्वागमप्रणेता च वाञ्छितार्थप्रदर्शनः 28 नामानि मदीयानीति यः पठेत् प्रत्युशेषदया युक्तो मूको वाचस्पतिर्भवेत् महामन्त्रमयानीति मम नामानकीर्तनं महाप्रज्ञामवाप्नोति नात्र कार्या विचारणा इति श्रीरुद्रयामले प्रज्ञाविवर्धनस्तोत्रं सम्पूर्णम्।